श्रीमद् रामायणे सुन्दरकाण्डे अष्टषष्टितमः सर्गः। अताहम् उत्तरं दिव्या पुनरुक्तः स सम्भ्रमः। तव स्नेहात् नरव्याघ्र सौहार्दादनुमान्य वै। एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया। यथा मामाप्नुयात् शीघ्रं हत्वा रावणमाहवे। यदि वा मन्यसे वीर वसैकाहमरिन्दम। कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चाप्यल्पभाग्यायाः सान्निध्यात् तव वानर। अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणम्। गते हि त्वयि विक्रान्ते पुनरागमनाय वै। प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तव दर्शनजः शोको भूयो मां परितापयेत्। दुःखात् दुःखपरा भूतां दुर्गतां दुःखभागिनीम्। अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः। सुमहां त्वत्सहायेषु हैरिक्षेषु हरीश्वर। कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं। तानि हैरिक्षसैन्यानि तौ वानरवरात्मजौ। त्रयाणामेव भूतानां सागरस्यास्य लङ्घने। शक्तिः स्यात् वैनतेयस्य वायोर्वा तव वानघ। तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे। किं पश्यसि समाधानं त्वं हि कार्यविदां वरः। काममस्य त्वमेवैकः कार्यस्य परिसाधने। पर्याप्तः परवीरज्ञ यशस्यस्ते बलोदयः। बलैः समग्रैर्यदि मां हत्वा रावणमाहवे। विजयी स्वां पुरीं रामो नयेतत् स्यात् यशस्करम्। यथाहं तस्य वीरस्य वनादुपतिना हृता। रक्षसा तद्भयाद्येव तदा नार्हति राघवः। बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः। मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः। भवत्याः वशूरस्य तथा त्वम् उपपादय। तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं। निशम्याहं ततः शेषं वाक्यम् उत्तरमब्रवम्। देवि हैरिक्षसैन्यानाम् ईश्वरप्लवताम्बरः। सुग्रीवः सत्त्वसम्पन्नः तवार्ते कृतनिश्चयः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः। मनःसङ्कल्पसम्पाता निदेशे हरय स्थिताः। येषां नोपरि नादास्तात् न तिर्यक् सज्जते गतिः। न च कर्मसु सीदन्ति महत्स्वमिततेजसः। असकृत्रिमहाभागैः वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः। मद्विशिष्टा च तुल्याश्च सन्ति तत्र वनौकसः। मत्तः प्रत्यवरः कश्चित् नास्ति सुग्रीवसन्निधौ। अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः। न हि प्रकृष्टा प्रेष्यन्ते हि इतरे जनाः। तदलं परितापेन देवि मन्युर्व्यपैतु ते। एगोत्पातेन ते लङ्कां येष्यन्ति हरियूतपाः। मम पृष्ठगतौ तौ च चन्द्रसूर्याविबोधितौ। त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः।
अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्षसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नकदं चायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्रावान् क्षिप्रं द्रक्षसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् अचिरात् श्रोषसि स्वनं निवृत्तवनवासं च त्वया सार्धम् अरिन्दमम् अभिषिक्तम् अयोध्यायां क्षिप्रं द्रक्षसि राघवं ततो मया वाग्भिरधीनभाषिणा शिवा विरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तदा विपीडिता। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे अष्टषष्टितमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।